श्रीविष्णोरष्टाविंशति नाम स्तोत्रम् अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चक्ष्व केशव श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनम् गोविन्दम् पुण्डरीकाक्षम् माधवम् मधुसूदनम् पद्मनाभं सहस्राक्षं, वनमालिं हलायुधम् गोवर्धनं हिषीकेशम् वैकुंठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवाम् कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलम् प्राप्नोति मानवः अमायाम् वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन् नित्यम् सर्वपापैः प्रमुच्यते इति श्रीकृष्णार्जुनसंवादे श्रीविष्णोर् अष्टाविंशतिनामस्तोत्रम् सम्पूर्णम्